तत्र मूले अप्रत्यान्तः इति किम्? तत्रैव विभक्ति विशिष्टयोर्माभू न च अन्तवद्भावेन काण्डे पुटे इत्यादौ प्रातिपदिकत्वं स्यादेव। तथा च ह्रस्वो नपुंसके इति ह्रस्वत्वं सोरुत्पत्तिश्च स्यादिति वाच्यं न च वाच्यम्। कार्यकाल पक्षेन इष्ट सिद्धे, कार्यकाल पक्षेन इष्ट सिद्धे कथमिति चेत् तत्र कार्यकाल पक्षे यदा कार्यं तदा संज्ञा एतावता काण्डे कुण्डे इत्यादि स्थले यदा कार्यं कर्तव्यम् अभीष्टमस्ति तदानीं यदा प्रातिपदिक संज्ञा अस्माभिः क्रियते चेत् तर्हि परादिवद्भावेन तत्र प्रत्ययत्वम् आगमिष्यति काण्डे इत्यत्र। अतः प्रत्ययत्वमादाय प्रत्यान्तपरिदासतया तस्य प्रातिपदिक संज्ञायाः निवारणं भविष्यति, प्रातिपदिक संज्ञा न भविष्यति। एतावता कार्यकाल पक्षे इष्ट सिद्धि। एतावता किं सिद्धं? यथोद्देश्य पक्षे क्लेशः अस्ति इदानीं यावत्, यतोहि तं यथोद्देश्य पक्षं विहाय कार्यकाल पक्षे समाधानम् उपस्थापितम्। अतः मूलकारस्य इदं तात्पर्यमादाय शब्दरत्नकारः कथयति यथोद्देशेऽपि, अर्थात् यथोद्देशेऽपि विभक्त्येकादेशो नान्तवत्। मूले यथोद्देशेऽपि विभक्त्येकादेशो नान्तवत्। यथोद्देश्य पक्षेऽपि विभक्ते स्थाने यो हि एकादेशः तस्य अन्तवद् भावो न भवति। तस्य यदि अन्तवद् भावो न भविष्यति चेत् तदा किं भविष्यति? तस्य प्रातिपदिक संज्ञा न भविष्यति। प्रातिपदिक संज्ञा यदि न भविष्यति चेत् तर्हि तस्य ह्रस्वत्वं सुबुत्पत्तिश्च तस्य प्रसंग एव नास्ति। एतावता मूले तावत् इदम् उक्तम्। अवगतम्? विभक्त्येदेशो नान्तवत्। कथमिति चेत् अवगम्यते? क्लेशः नास्ति? तर्हि इदानीं यद् भवता उक्तं मूलकारेण यद् विभक्त्येकादेशो नान्तवत् तत्र किं मानम् इति चेत् प्रमाणतया उपस्थापयति मूले सप्तम्यधिकरणे च इति निर्देशात्। सप्तम्यधिकरणे च इत्यादि निर्देशात्, अर्थात् विभक्त्येकादेशो नान्तवद् भवति इत्यत्र प्रमाणम् अस्ति सप्तम्यधिकरणे इति निर्देश एव। सप्तम्यधिकरणे इति निर्देश एव प्रमाणम् अस्ति। कथं प्रमाणम् इति चेत् यदि विभक्त्येकादेशो नान्तवत् स्यान्नाम तर्हि अधिकरणे इत्यत्र अधिकरण शब्दात् सप्तम्येकवचने गि इत्यादि जाते अनुबन्धलोपे गुणे एकादिशे कृते अत्रापि अन्तवद्भावेन तस्य प्रातिपदिकत्वम् आदाय अत्रापि ह्रस्वः स्यात्। यदि ह्रस्वः स्यात् तर्हि अधिकरणे इति प्रयोगः न स्यात्। परञ्च भगवता पाणिनिना सप्तम्यधिकरणे इत्यत्र अधिकरणे इति निर्दिष्टम्। एतावता ज्ञायते यद् विभक्त्येकादेशो नान्तवत् इति। तो यथोद्देश्य पक्षेपि यदि प्रातिपदिक संज्ञा इष्टा चेत् तर्हि तस्य प्रातिपदिक संज्ञायां सत्यामपि विभक्त्येकादेशो नान्तवद् इति नियमेन तत्र अन्तवद्भावाभावात् तत्र अन्ते प्रत्ययत्वमेव अस्ति।
प्रत्ययत्वे च प्रत्यान्तत्वं प्रत्यान्तत्वे च प्रत्यान्तपर्युदासेन तस्य प्रातिपदिकसंज्ञायाः अभावः। तस्मात् न च कार्यकालपक्षे दोषः न च कार्यकालपक्षे हरस्वापत्तिः सुत्पत्तिरूपः दोषः न च यथोद्देशपक्षे इति मूले तावत् सर्वं प्रतिपादितम्। अवगतम्? अत्र तदेव उच्यते यथोद्देशेऽपि शब्दरत्ने अपि न कार्यकालपक्षेऽपि अपि न एतेन किं जातम्? यथोद्देशपक्षेऽपि दोषो नास्ति, कार्यकालपक्षेऽपि दोषो नास्ति। कथमिति चेत् कथयति श्रूयतां न हि तत्र पक्षे कार्यकालपक्षे यथोद्देश्य पक्षे नहीं कार्य तत्र नाम यथोद्देश्य कार्यकाल पक्षस्य तो मूले लिखितम् अस्ति, अतएव तत्र चर्चा नास्ति। यथोद्देश्य पक्षेपि दोषः नास्ति, तर्हि यथोद्देश्य पक्षे दोषः नास्ति, एतावता यथोद्देश्य पक्षस्य इदानीं चर्चा विष्टा अस्ति। तत्र अर्थात यथोद्देश्य पक्षे एक यत्र एकादेशो भवति कांडे कुंडे इत्यादौ उपदेशेन एक वाक्यता, उपदेशेन अर्थात यथोद्देश्य पक्षे यदा संज्ञा क्रियते तदानीमेव विधिसूत्रेण सह एकवाक्यतया अर्थबोधो भवति। यथोद्देश्य पक्षे यदा संज्ञा तदा एव सूत्रेण सह एकवाक्यतया अर्थबोधे जाते। अंतादिवच्यति सूत्रेण अंतवद्भावे एकवाक्यतया विभक्ति एकादेशः इदानीम् अंतवद्भावत्वेन यः उपस्थापितः अवगतम्, तस्मिन् पक्षे अपि उपदेशकालेन अर्थात उपदिष्टस्य अतिदेश पदार्थस्य एव विभक्त्येकादेशो नान्तवद्भवति इति ज्ञापनं तदानीमेव भवति इति नास्ति। उद्दिष्टस्यापि विभक्त्येकादेशो नान्तवद्भवति, उपदिष्टस्य एव विभक्त्येकादेशो नान्तवद्भवति, अत्र न भवति, अत्र किमपि मानं नास्ति। अर्थात एकस्मिन् पक्षे अतिदेशेन अन्तवद्भावो भवति, एकस्मिन् पक्षे अन्तवद्भावो न भवति, अत्र किमपि मानं नास्ति। तो यथा कार्यकालपक्षे यथा कार्यकालपक्षे विभक्त्येकादेशो नान्तवत् एवमेव यथोद्देशपक्षेऽपि विभक्त्येकादेशो नान्तवत् भावः स्वीकर्तव्यः। विभक्त्येकादेशो नान्तवत् भावः स्वीकर्तव्यः। अतएव उच्यते तत्र पक्ष उपदेशेन एकवाक्यतया अतिदेशेन अत्र मानम् अस्ति। अतिदेश वाक्यतयैव ह्रस्व प्राप्तेः सुवचत्वात्। तत्र तस्मिन् पक्षे अतिदेशं कृत्वा ह्रस्वस्य प्राप्तिः एतावता अत्रापि ह्रस्वस्य प्राप्तिः भवति। परञ्च यथा विभक्त्येकादेशो नान्तवत् कार्यकालपक्षे स्वीक्रियते एवमपि यथोद्देशपक्षेऽपि स्वीकर्तव्यम्। और यदा विभक्त्येकादेशो नान्तवत् न भविष्यति चेत् तर्हि प्रत्यान्तत्वमादाय प्रत्यान्तपर्युदासेन तस्य प्रातःह्रस्वस्य निवारणं स्यात्। अवगतम्? तर्हि तत्र किं मानम् इति चेत् मूले पठितं सप्तम्यधिकरणे च इत्यादि स्थले। अत्र द्वितीयमपि मानम् उपस्थापयति। तर्हि ह्रस्वो नपुंसके इति सूत्रे प्रातिपदिकग्रहणं वा द्वितीयं प्रमाणं किम् उपस्थापयति? एकं प्रमाणं दत्तं किं? सप्तम्यधिकरणे। द्वितीयं प्रमाणं
हरस्वो नपुंसके इति। अत्र प्राक्पदिग्रहणं प्रमाणं वर्तते यद् यथोद्देशपक्षेऽपि विभक्त्येकादेशो नान्तवद् न भवति। अत्र प्रमाणम् उपस्थापय। अवगतम्? कथं प्रमाणम्? कथं प्रमाणम् इति अस्माभिः चर्चा कर्तव्या। सूत्रं किमस्ति? हरस्वो नपुंसके इति सूत्रमस्ति। प्रातिपदिक नपुंसक विशिष्टस्य प्रातिपदिकस्य किं भवति? हरस्व प्राप्यते। यत्र कुत्रापि नपुंसकत्वं भवति तत्र प्रातिपदिकत्वं तु भवत्येव। नपुंसकत्वं यत्र कुत्रापि भविष्यति तत्र यतो हि प्रातिपदिकार्थे एव नपुंसकत्वस्य अन्वयः। अवगतं? नावगतं? यत्र कुत्रापि नपुंसकत्वम् अस्माभिः ज्ञायते तत्र सर्वत्र प्रातिपदिकार्थत्वम् अस्ति न वा? अस्ति चेत् तर्हि नपुंसके इति उक्तमेव। नपुंसके नपुंसके इति कथन मात्रेणैव प्रातिपदिकार्थस्य उपस्थितिः भविष्यति न वा? भविष्यति। तर्हि हरस्वः इति सूत्रे उक्तमेव। हरस्वः इति सूत्रे तर्हि हरस्वो नपुंसके प्रातिपदिकस्य इत्यत्र प्रातिपदिकग्रहणेन यो हि अस्माकम् अभीष्टः स च अभीष्ट तस्य अभीष्टस्य सिद्धिः प्रातिपदिकग्रहणं विनापि भवितुम् अर्हति न वा? भविष्यति न? कथं? यतो हि यत्र यत्र नपुंसकत्वं भवति तत्र तत्र प्रातिपदिकत्वं तु भवत्येव इति सिद्धान्तः। तो यदा प्रातिपदिकत्वं स्वतः एव आगमिष्यति तर्हि नपुंसके इति कथन मात्रेणैव प्रातिपदिकस्य उपस्थिति सत्यां हरस्वस्तु स्वतः एव भविष्यति। पुनः प्रातिपदिकग्रहणं कथम्? अवगतं? तर्हि प्रातिपदिकग्रहणं कृतं भगवता पाणिनिना तदेव प्रातिपदिकं कृतं प्रातिपदिकं विशेष नियमं द्योतयति यद् विभक्त्येकादेशो नान्तवत्। विभक्त्येकादेशो तो प्रातिपदिकग्रहणेनैव अत्र विभक्त्येकादेशो नान्तवत् इति पक्षः यदा आगच्छति तर्हि अस्मिन् पक्षेपि तस्य अन्तवद्भावाभावात् तत्र प्रत्यान्तत्वम् अर्थवद्धातुर प्रत्ययप्रातिपदिकम् इति सूत्रे यावत् प्रत्यान्तपर्युदासः न क्रियते चेत् तावत् अस्य निवारणं न भविष्यति। हरस्वस्य प्राप्तिः स्यादेव। अवगतम्? अतः प्रत्यान्तपर्युदासतया तस्य वारणं सम्भवम्। अवगम्यते? एतावता यथोद्देशपक्षेपि कार्यकालपक्षेपि समानरूपेण प्रत्यान्तपर्युदासस्य आवश्यकता अस्त्येवेति सिद्धान्तः इदानीं यावत् सुस्थितः। अवगतम्? तदेव उच्यते यथोद्देशपक्षेपि प्रातिपदिकग्रहणं वा नपुंसकवृत्तित्वस्य प्रातिपदिकधर्मत्वात् नपुंसके वर्तमानस्य इत्यर्थेनैव प्रातिपदिकलाभे सिद्धे तस्य व्यर्थत्वात्। अवगतम्?
नहीं तत्र पक्षे उपदेशेन एक वाक्यता, उपदेशे अर्थात यथोद्देश्य पक्षे यदा उपदेश काले संज्ञा भवति तदानीं यथोद्देश्य पक्षे एक वाक्यतया अतिदेशेन, अतिदेशेन अर्थात अंतवद्भावं कृत्वा तस्य अतिदेशः क्रियते चेत् तर्हि तदानीमपि सूत्रैकवाक्यतया सह अतिदेशत्वात् तत्र विभक्त्येकादेशो नान्तवद् भवति, प्रत्यय आगच्छति, प्रत्यान्तत्वात् प्रातिपदिक संज्ञा न भविष्यति। अतएव इति भवता यदुच्यते यत् उपदेशवाक्येनैव भवति, अतः अत्र न भविष्यति। एवं स्थिति विभक्त्येकादेशो नान्तवत् इति एकस्मिन्नेव पक्षे नास्ति। एकस्मिन् पक्षे सुपस्थातम् अयं पक्षः यथोद्देश्य पक्षे अपि भविष्यति, अत्रापि विभक्त्येकादेशो नान्तवत् इति सिद्धान्तः अस्त्येवेति। तत्र किं मानम्? तत्र द्वितीयं मानम् उपस्थापयति। हरस्वो नपुंसके प्रातिपदिकस्य इत्यत्र प्रातिपदिकग्रहणमेव अत्र मानमस्ति। अवगतम्? तदेव उच्यते प्रातिपदिकग्रहण मूल शब्दरत्ने प्रातिपदिकग्रहणं वा इति कथनेन किमुच्यते? वा इति अत्र वैकल्पिकमपि तत् प्रमाणमपि अस्ति, एतदपि प्रमाणम् अस्ति। तर्हि कथम् इति चेत् तस्यैव अर्थं विवृणोति अत्र शब्दरत्नकारः। नपुंसकवृत्तित्वस्य अर्थात् नपुंसके यः नपुंसकनिष्ठः धर्मः वृत्ति धर्मः तस्य प्रातिपदिकधर्मत्वात् स एव प्रातिपदिकधर्मः वर्तते, तस्य अतिदेशः क्रियते। तर्हि तन्नपुंसके वर्तमानस्य तत्रैव नपुंसकत्वम् अस्ति। अवगतम्? तर्हि तस्य नपुंसके इति कथनेनैव तत्र प्रातिपदिकधर्मस्य स्वतः सिद्धत्वात् प्रातिपदिके नपुंसके प्रातिपदिकार्थे नपुंसके हरस्वः स्यात् इति अर्थलाभे सिद्धे एवं भूतः अर्थः स्वयमेव आगमिष्यति। तर्हि प्रातिपदिकग्रहणं कथम्? अवगतम्? व्यर्थस्य व्यर्थत्वात्, तस्य व्यर्थत्वात् नाम प्रातिपदिकग्रहणस्य व्यर्थत्वात्। अवगतम्? इति भावः इति तात्पर्यम्। उक्तार्थे अर्थात् उक्तार्थे इति भवत्पक्षे इति मूलकारपक्षे अर्थात एकस्मिन्नेव पक्षे इति भवति, एकस्मिन्नेव पक्षे भवति। भवतां पक्षे भवतां दृष्ट्या विभक्ति एकादेशो नान्तवत् इति स्वीकारे तथा कश्चन क्लेशोऽपि वर्तते। कश्चन कीदृशः क्लेशः? तर्हि शब्दरत्नकारः कथयति यत्र यत्र अर्थात व्याकरणे व्यर्थीभूतस्य शास्त्रस्य व्याकरणे यद्व्यर्थं भवति तत्र कार्यत्रयं भवति। किं? तत्र किं? सामान्य नियमे संकोचः, सामान्य नियमे अवगतं न वा? यत् किमपि व्यर्थं भवति तेन कार्यत्रयं भवति। नियम्य शास्त्रे संकोचः, नियम्य शास्त्रे प्रथमं कार्यं। यथा अर्थवत् धातुरः प्रत्ययः प्रातिपदिक सूत्रमस्ति, कृतद्धित समासाश्च इति सूत्रमस्ति। समासग्रहणं व्यर्थं, समासग्रहणं तर्हि व्यर्थीभूतं शास्त्रं नियामकं, तच्च शास्त्रं किं? समासग्रहणं। समास तत्र व्यर्थीभूतं शास्त्रं समास इति। तर्हि नियामकं शास्त्रं नियम शास्त्रं कुत्र नियमः क्रियते? यस्मिन् नियमः क्रियते तत्र कुत्र नियमः क्रियते? अर्थवत् धातुरः प्रत्ययः प्रातिपदिकम् इत्यत्र।
अतः अर्थवत् धातुर प्रत्यय प्रातिपदिकम् इति सूत्रस्य यो हि अर्थः तस्मिन् अर्थे संकोचः। तस्मिन् अर्थे एतावता किं भविष्यति? तस्य सूत्रस्य अर्थः धातुं प्रत्ययं प्रत्यांतं समासात् रिक्तं यद अर्थवत् शब्द स्वरूपम तस्य प्रातिपदिक संज्ञा से। हाँ? तो प्रातिपदिक जो यह व्यापकत्व धर्म तत्र संकोचो भवति न भवति। नियम शास्त्रे संकोचः। व्यर्थीभूतं शास्त्रं समासशास्त्रं। समासशास्त्रं व्यर्थीभूय नियमः करोति। कुत्र नियमः करोति? अर्थवत् धातुर प्रत्यय प्रातिपदिके। तो नियमः केन रूपेण नियमः? तस्मिन् अर्थे संकोचः। तस्मिन् अर्थे अर्थवत् धातुर प्रत्यय इति सूत्रस्य अर्थे संकोचः। संकोचः क्रियते अनेन व्यर्थीभूतेन शास्त्रेण। प्रथमं कार्यं तस्मिन् अर्थे संकोचः। इदानीम् अयं प्रश्नः, तो समासस्यापि तेन सूत्रेणैव प्रातिपदिकसंज्ञा न। तत्र द्वितीयं फलं स्वांशे चरितार्थं। स्वांशे अर्थात समासस्य प्रातिपदिक संज्ञा कृतधित समासाश्च इति सूत्रेणैव भवति। अवगतम्? स्वांशे चारितार्थ्यम् एतावता समासस्य प्रातिपदिक संज्ञा समासे नैव समास ग्रहणेनैव तदेव चारितार्थता। तृतीयं किं फलं? फलमन्यत्र। तृतीयं किम्? अन्यत्र फलं। समास ग्रहणस्य किं फलं? तेन वाक्यस्य न। तेन वाक्यस्य प्रातिपदिक संज्ञा न भवति। तो यत्र यत्र व्यर्थीभूतं शास्त्रं भवति तत्र कार्यत्रयं भवति। हाँ? नियामक शास्त्रेण नियम्य शास्त्रे संकोचः, स्वांशे चारितार्थ्यं, फलम् अन्यत्र। फलम् एतत् कार्यं त्रयं भवति सर्वत्र व्यर्थीभूतेन शास्त्रेण। हाँ। समासं वैयर्थं यदि न स्यात् व्यर्थीभूय सिद्धे सति आरभ्यमानो विधि नियमाय कल्प्यते इति नियमः अस्ति। यदि अन्येन केनापि नियमेन कार्यस्य सिद्धि भवति, पुनश्च यदि अन्यो विधि आरभ्यते तदा सविधि व्यर्थ एव भवति, व्यर्थीभूय नियमाय कल्प्यते। व्याकरणस्यैव इदं तत्त्वं। व्यर्थमपि शास्त्रं किमपि नियमं करोति। एतद् वैशिष्ट्यं व्याकरणस्य। व्याकरणे किमपि व्यर्थं नास्ति। यदि व्यर्थमपि भवति चेत् तर्हि किमपि दृढयति। अवगतम्? तर्हि प्रथमं तावत् समासस्य अर्थवत् धातुर प्रत्यय प्रातिपदिकम् इति सूत्रेणैव समास सिद्धा। तत्र प्रत्यांत तदादित्वा भावात् तत्र इति पठितमस्ति सर्वे, है ना? तर्हि समास ग्रहणं किं कृतं? विधि। अयं विधि व्यर्थः। यदा व्यर्थः जातः तदा व्यर्थीभूय किं करोति? किं नियमं करोति? इति फलम्। इति तु फलं भवति। समासस्य प्रातिपदिक संज्ञा अपि भवति। तो समासस्य प्रातिपदिक संज्ञा भवति। कथं भवति? समासग्रहणेन। कथं?
स्वांस्य चारितार्थत्वा कथम स्वांस्य चारितार्थम तदा ये भविष्यति यदा समासस्य प्रातिपदिक संज्ञा समासेन स्यात्। अवगतम। परंच तथित अर्थवत् धातुर प्रत्यय प्रातिपदिके इति सूत्रेण यत्र सर्वत्र प्रातिपदिक संज्ञा भवति स्म समासस्थलेपि तत्र संकोचम व्यवस्थापयति। अयि भोः समासात् रिक्तस्थले एव प्रत्यय भिन्नं प्रत्यांत भिन्नं यत् अर्थवत् शब्द स्वरूपं तस्य प्रातिपदिक संज्ञा भवता कर्तव्यम्, अन्यत्र न। किम अत्र विधि न भविष्यति। अयं नियमः कुतः आगतः? अयं नियमः कुतः आगतः? समासस्य प्रातिपदिक संज्ञा तेन सूत्रेण न स्यात् इति नियमः कथम् आगमिष्यति? विना व्यर्थं नियमस्य उपपादनं न। अतः तत्र संकोचः भवत्येव यत् समासात् रिक्तस्थले एव अर्थवत् धातुर प्रत्यय प्रातिपदिकं सूत्रेण प्रातिपदिक संज्ञा भविष्यति। समासस्य प्रातिपदिक संज्ञा तु स्वांस्य चारितर्थत्वात् समासग्रहणेन भविष्यति। अतस्य फलं किं भविष्यति? वाक्यस्य न। तो यत्र यत्र शास्त्रं व्यर्थं भवति तत्र तत्र स्वांस्य चारितार्थ्यम् आवश्यकम्। यदि स्वांस्य चारितार्थं न भवति चेत् तर्हि तस्य अव्यापकत्वं स्यात्। अवगतम्? अवगतम्? अतः अत्रापि कथयति भवदोक्त अर्थात शब्दरत्नकारः कथयति भवता इदानीं यदि उच्यते यत् कार्यकालपक्षे एवं क्रियते चेत् तर्हि भवताम् अर्थस्वीकारे एकस्मिन्नेव पक्षे विभक्त्येकादेशो नान्तवत् इति स्वीकारे अवगतम् दोषः आगच्छति। मत्पक्षे तु दोषः नागच्छति। किमाकारकः दोषः? भवत्पक्षे स्वांशे चारितार्थत्वं न। भवत्पक्षे स्वांशे चारितार्थत्वं न भविष्यति इति शब्दरत्नकारः कथयति। अतः यथोद्देश्यपक्षेपि प्रातिपदिकग्रहण सामर्थ्यात् विभक्त्येकादेशो नान्तवत् यथा तत्र भवता क्रियते तथा अत्र मत्पक्षे तावत् स्वीकर्तव्यम् इति तात्पर्यम् आगच्छति। अवगतम्? तदेव उच्यते। यदि कश्चन प्रश्नः अतएव यद्यपि उक्त तदेव मूले किं लिखितम्? उक्तार्थे वा सामान्यापेक्षकं ज्ञापकम् अस्तु। सामान्यापेक्षकं ज्ञापकम् अस्तु सर्वत्र। सर्वत्र इति कथनेन यथोद्देश्यपक्षेपि कार्यकालपक्षेपि एवं ज्ञापकं भवेत् यद् विभक्त्येकादेशो नान्तवत् भवति इति। विभक्त्येकादेशो नान्तवत् भवति इति सर्वत्र सामान्य ज्ञापकं भवेत् तदेव वरम्। अवगतम्? अत्र कथयति यदि सामान्यापेक्षत्वं न स्वीक्रियते चेत् सामान्यापेक्षम् उक्तं न तत्प्रतीकमादाय शब्दरत्नकारः कथयति अन्यथा अन्यथा हरस्वः एव स्यात्। अन्यथा स्वादित हरस्व एव न स्यात्। हरस्व एव स्वादित्पत्तिस्तु स्यादेवेति। अर्थात भवतां कथनं यद विशेष स्थले एव विभक्त्येकादेशो नान्तवद् भवति इति विशेषापेक्षं ज्ञापकं वर्तते न सामान्यापेक्षं ज्ञापकं वर्तते इति यदि स्वीक्रियते चेत् तर्हि भवत्पक्ष स्वीकारेण हरस्वत्वं तु न भविष्यति परंतु स्वादित्पत्तिस्तु स्यादेव।
तत्कथम स्यादेव यतो ही ए विभक्त्येकादेशो नान्तवत् इति पक्षम आसाधीकृत्य यदा कांडे इति उदाहरणमस्ति न, कांड ङि इ अकारिकारयोः गुणे कृते कार्यकाल पक्षे तत्र परादिवद् भावेन स्वीकारे विभक्ति स्थाने यो हि एकादेशः तस्य अंतवद्भावत्वं न स्वीक्रिय अंतवद्भावत्वं तत्रैव स्वीक्रियते चेत् तर्हि प्रातिपदिकत्वं तस्य कथं स्यात्। प्रातिपदिकत्वं तत्रापि आगमिष्यति, यतोहि प्रातिपदिक संज्ञा कस्य भविष्यति, संपूर्णस्य काण्डे इत्यस्य, काण्डे इत्यस्य प्रातिपदिकत्वं अप्रातिपदिकत्वं यदा स्यात् तदा स्वादुत्पत्तिः इत्येव न इदानीं भवतां पक्षः। अवगम्यते न वा? सीधी सीधी दो बात समझ लो। पहले हम कह रहे हैं कि देखिए, प्राचीन कह रहे हैं कि ये जो नियम है ये विशेषापेक्ष नियम है। हम कह रहे हैं कि नहीं, ये विशेषापेक्ष नियम नहीं है। तो ये क्या है भैया? सामान्यापेक्ष ज्ञापक है। हमने कहा कि भाई क्यों इसको सामान्यापेक्ष मानते हो, मानना चाहते हो, विशेषापेक्ष क्यों नहीं ज्ञापक मानोगे? तो कहते हैं कि आपके पक्ष को स्वीकार करने पर क्या होगा कि यह जो नियम है विभक्ति एकादेशो नान्तवत्, ये नियम स्वांश में चरितार्थ नहीं होगा। ये नियम स्वांश में चरितार्थ नहीं होगा। ये मूल प्रश्न को ध्यान रखो। पहले आपके मूलकार के कहने पर, मूलकार के द्वारा नियम स्वीकार करने पर स्वांश में चरितार्थता नहीं होगी। ये प्रश्न अभी ध्यान रखो। अवगतम? कब? जब इस नियम को विशेषापेक्ष मानोगे। किस नियम को? विभक्ति एकादेशो नान्तवत्। इस नियम को यदि विशेषापेक्ष मानते हैं तो ऐसी स्थिति में क्या दोष उपस्थित हुआ? स्वांश में चरितार्थता नहीं होगी। अवगतम? क्योंकि ह्रस्वो नपुंसके प्रातिपदिकस्य, इसका अर्थ केवल क्या होगा? नपुंसके विद्यमानस्य प्रातिपदिकस्य ह्रस्वे कर्तव्ये विभक्त्येकादेशो नान्तवद् भवति, ये अर्थ होगा। आपके कहने पर क्या अर्थ होगा? विशेषापेक्ष यदि मानेंगे तो आपके हिसाब से ह्रस्वो नपुंसके प्रातिपदिकस्य इस सूत्र का अर्थ क्या होगा? ह्रस्वे कार्ये कर्तव्ये विभक्त्येकादेशो अंतवद् भावो न भवति, यही तो होगा। अब ऐसी स्थिति में जब स्वीकार करेंगे तो ह्रस्व के कर्तव्य करने पर, ह्रस्व तो कर देंगे, तो प्रातिपदिक का जो अंश है इसमें अतिदेश नहीं हो पाएगा। इसमें अतिदेश नहीं हो पाएगा। अब जब, क्योंकि विभक्ति एकादेशो नान्तवत्, तो प्रातिपदिकत्व के ग्रहण करने पर विभक्ति का एकादेश अंतवद् भाव नहीं होगा। अंतवद् भाव नहीं होगा तो इसमें अतिदेश नहीं होने के कारण सुउत्पत्ति जो है उस सुवत्पत्ति का निषेध नहीं होगा। और सुउत्पत्ति का जब निषेध नहीं होगा तो सु की उत्पत्ति तो वहां होने लग जाएगी। अब वहां जब होने लगेगी तो वो स्वांश में उसको जो चरितार्थ होना चाहिए था वो चरितार्थत्व नहीं होगा। तो इससे क्या हुआ? एतेन ह्रस्वे कर्तव्ये प्रातिपदिकस्य अतिदेशे असत्वेपि सुवुत्पत्तौ अंतवद्भावस्य निषेध अभावात, अंतवद्भाव का निषेध नहीं होने के कारण जब हम सुत्पत्ति जो है वो तो हो ही जाएगा आपके पक्ष में। अतः
सामान्यापेक्ष जब हम ज्ञापन स्वीकार करेंगे तो चाहे ह्रस्व विधि हो चाहे स्वादित्पत्ति विधि हो, ह्रस्व विधौ वा स्वादित्पत्ति विधौ वा उभयत्र विभक्ति एकादेशो नान्तवद् भवति इति नियम स्वीकारे प्रत्यांत परिदासतया सर्वत्र प्रातिपदिक संज्ञाया निषेधो भविष्यति, अतः कुत्रापि क्लेशो नास्ति। ये सिद्धांत यहाँ तक उपस्थापित किया। उसी बात को करते हैं कि उक्तार्थे विभक्ति एकादेशो नान्तवद् भावे सामान्यापेक्षम, अन्यथा ह्रस्व एव न स्यात् स्वादित्पत्तिस्तु स्यादेवेति भावः। अब ये दोनों पक्ष उपस्थापित कर दिया। तीन अर्थ क्या किया? नियम शास्त्र में संकोच कर दिया कि भाई इसका अर्थ ये होगा ह्रस्व नपुंसक प्रातिपदिकस्य का कि भाई जहाँ प्रातिपदिक अर्थ विशिष्ट होगा नपुंसकत्व होगा वहां ह्रस्व होगा, समझे कि नहीं? और ये अर्थ किया पूरा ह्रस्व नपुंसक विशिष्ट विभक्ति एकादेश अंतवद भाव से रहित स्थल पर ये करेगा। इससे क्या हुआ? कांडे कुंडे इत्यादि में नहीं हुआ, नहीं समझे कि नहीं? और स्वांश में चरितार्थ हुआ, यही प्रातिपदिक ग्रहण चरितार्थ हो गया, प्रातिपदिक को मान करके। तो प्रातिपदिक अपने अंश में चरितार्थ हुआ, फल हुआ कि कांडे इत्यादि में ह्रस्व नहीं हुआ, और विभक्ति एकादेशो नान्तवत् इस नियम का इस अर्थ का संकोच कर दिया। किसमें? ह्रस्व नपुंसक प्रातिपदिक से सूत्र में अंतवत् भाव किया ना भाई, उसका क्या अर्थ होगा? अभी ह्रस्व नपुंसक प्रातिपदिक का अर्थ का क्या करते हो? इतना ही तो केवल करते हो कि प्रातिपदिकस्य विशिष्टस्य ह्रस्व स्यात्, यही तो अर्थ करते हो। तब अर्थ क्या होगा? विभक्त्येकादेश अंतवद अतिरिक्तस्य, विभक्त्येकादेश भावातिरिक्तस्य स्थलस्य ह्रस्वस्य नपुंसक प्रातिपदिकस्य ह्रस्व स्यात्, उसके अर्थ में अब फल प्राप्त होगा। अवगतम? यहां तक के तो सिद्धांत में कह दिया। अब एक नया पक्ष उपस्थापन कर रहे हैं जो ये पूरे का सार है। अब इसकी व्याख्या ज्यादा नहीं करेंगे क्योंकि उलझने की बात नहीं हुई, इसीलिए पहले सामान्य चीज समझ लेना। अब कहने जा रहे हैं शब्द रत्नकार कि पक्ष उठा रहे हैं कि ये जो इतनी सारे आपने किए हैं कि मूलकार का ये तात्पर्य अभी तक भाई प्रत्यांत परिदास आवश्यक है, प्रत्यांत परिदास नहीं करेंगे तो प्रत्यांत परिदासाभावे कांडे कुड्डे इत्यादि स्थलेपि प्रातिपदिक विभक्त्येकादेशो नान्तवत् इत्यादिना तत्र ह्रस्वत्व वारणं न स्यात्, एतावता प्रत्यांत परिदासः आवश्यकः। कार्यकाल पक्षेपि यथोद्देश्य पक्षेपि इति सिद्धान्तः स्थापितः। परं शब्दरत्नकारः अत्र स्वकीयं पृथगेव मतम् उपस्थापयति। अत्र पृथग मतम कीदृशं मतम् इति सामान्यं कि यत् प्रत्यांत परिदासस्य आवश्यकता नास्ति इति पक्षम् उपस्थापयति। इदानीं भवता किमुच्यते? यदि प्रत्यांत परिदासः न क्रियते चेत् तर्हि एवं एवं प्रकारकः दोषः भविष्यति। शब्दरत्नकारस्य तात्पर्यं प्रत्यांत परिदासस्य आवश्यकता नास्ति। ये केऽपि दोषाः भवद्भिः उपस्थापिताः तेषां सर्वेषां दोषानां निवारणं प्रत्यांत परिदासं विनापि संभवम्। अवगतम्? अतएव इस पक्ष को यद्यपि इत्यादि शब्द से उठा रहे हैं। क्या? अब ध्यान दो, यही मूल है। जब भी हमको कहते हैं कोई चीज यद्यपि, तो ये सापेक्ष हो जाता है किसमें? तथापि।
यद्यपि यदि ऐसा होगा तो, अगर मैं गया तो, मैं गया तो था लेकिन, लेकिन आते ही काम बिगड़ गया, बिगड़ गया ना। यद्यपि से शुरू करने का मतलब ही है कि कहीं न कहीं कुछ अरुचि आएगी। समझ में आ रही बात की नहीं? तो अभी उसको सीधी भाषा में समझ लो, सार रूप में, फिर उसकी चर्चा करेंगे क्योंकि उस चीज को समझने में आसानी नहीं। यद्यपि प्रत्यांत परिदास न कर्तव्य, यद्यपि प्रत्यांत परिदास, प्रत्यांत परिदासम विनैव सर्वे दोषाः निवार्यन्ते। अवगतम? तथापि, तथापि एतत् क्लिष्ट कल्पनापेक्षया, तथापि एतत् क्लिष्ट कल्पनापेक्षया प्रत्यांत परिदास एव कर्तव्य। तथापि, बात समझ में आ गई बात? बहुत सारे अनेके अनेके पक्षाः सन्ति, तान् पक्षान् आश्रित्य प्रत्यांत पर्युदासस्य अभावेपि अस्माकं कार्यं सेत्स्यति, परञ्च तादृश तादृश क्लिष्ट कल्पना अस्माभिः कर्तव्या भवति। एतावता लाघवात् वरम इदमेव अस्ति यत् प्रत्यांत परिदासः कर्तव्यः, स्वीकर्तव्यः इति सारांशः। अवगतम्? अतएव उच्यते, हाँ, यद्यपि इदं प्रातिपदिक ग्रहणम, यद्यपि कुत्र हरस्वो नपुंसके प्रातिपदिक भवता किम उचितम हरस्वः स्यात् इत्येव न। हम कथयामः हरस्वस्य प्राप्तिरेव न, हरस्वस्य कथम हरस्वो नपुंसके प्रातिपदिकम इति सूत्रम यत्र हरस्व विधानं करोति, यत्र तत्र किमपि विशिष्टम अपेक्षितं भवति। तत्र यत्र सत्व प्रधानिकं प्रातिपदिकं भवति, यत्र सत्व प्रधानं प्रातिपदिकं भवति, तत्रैव तत्रैव हरस्वः, तत्रैव यत्र सत्व प्रधानं प्रातिपदिकं न भवति तत्र हरस्वो न भवति, हरस्वस्य प्राप्तिरेव नास्ति। हरस्व प्राप्ति रूपः यः दोषः भवद्भिः उपस्थापितः स च दोषः चिन्त्येव, स च दोषः कथं काण्डे इति यत् प्रातिपदिकं वर्तते तच्च प्रातिपदिकं न सत्व प्रधान प्रातिपदिकम, तच्च न सत्व प्रधान। कथमिति चेत् काण्डे इत्यत्र काण्ड ङि, काण्ड ङि सप्तमी एकवचने, सप्तम्याः कारकत्वम् अस्ति न वा? सप्तम्याः सप्तमी कारक वर्तते न अधिकरणे। और भवता किम् उच्यते? प्रकृति प्रत्ययोः प्रत्यार्थस्यैव प्राधान्यम्, प्रकृति प्रत्ययोः प्रत्यार्थस्य यदि प्राधान्यम् अस्ति चेत् तर्हि प्रत्ययः अत्र कः? घी प्रत्ययः। घी प्रत्यय अधिकरण कारकस्य प्राधान्यम्, अधिकरण तर्हि काण्डे इत्यत्र सत्वम् अप्रधान, सत्वम् चादयो असत्य इति सूत्रं पठितमस्ति। किं लिखितमस्ति?
असत्व इत्यस्य अद्रव्यार्थे इति उक्तम्। तर्हि सत्वं नाम द्रव्यं, सत्वं नाम तद्भिन्नम् असत्वम्। तो यदि सत्वं प्रथमं ज्ञायते चेत् तदा न असत्वं, सत्वाभाव एव। तो चादवे सत्ये इति सूत्रे अस्माभिः किमुक्तम्? अद्रव्यवाचिनः किमुक्तम्? एतावता अद्रव्यम् इति असत्वम्, अद्रव्यम् इति। तर्हि सत्वं नाम द्रव्यं, सत्वं नाम द्रव्यं, द्रव्यं च किम्? लिंग संख्या कारकान्वितं द्रव्य। क्योंकि द्रव्य पदार्थस्य द्रव्यत्वेन किमुच्यते लोकभाषा? यत्र स्वरूपे परिवर्तनं भवति द्रवत्वं भवति तदेव द्रव्यं। यत्र द्रवत्वं स्वरूपे परिवर्तनं, द्रवत्वं नाम ठोस पदार्थ द्वयमेव, गैस इति इत्यपि तत्रापि परिवर्तनं। ओ लोके तथा भवति। तो व्याकरणे यद् द्रव्यं भवति तस्य तात्पर्यम् इदमस्ति, तादृशः शब्दः यत्र लिंगान्वितः प्रयोगः, कारकान्वितः प्रयोगः, भिन्न भिन्न प्रयोगः यत्र भवति तादृशः शब्दः द्रव्यभूतः, तादृशः प्रातिपदिकार्थः द्रव्यत्वेन उच्यते इत्यर्थः। यच्च यत्र किमपि परिवर्तनं न भवति, लिंगस्य ग्रहणं न भवति। अवगतम्? यस्मिन् कस्मिन्नपि स्थितौ एकमेव रूपं स्यात् तदेव अद्रव्यं, तदेव च वा अव्यय इत्यादिकं यत् पदं वर्तते तद् तत्रापि कश्चन क्लेशः अस्ति, परञ्च सामान्येन किमुच्यते? यत्र परिवर्तनं न भवति एतादृशं शब्दस्वरूपं द्रव्यत्वेन अभिहितं भवति। अवगतम्? तर्हि अत्र काण्ड इति वर्तते, तो काण्ड इत्यत्र द्रव्यत्वम् अस्ति। अवगतम्? तो काण्ड इत्यत्र पृथक् काण्डभूतः यत्र वर्तते तत्र द्रव्य प्रधानं। तो यत्र द्रव्य प्रधानं भवति, अवगतम्, नपुंसकत्वं, तत्र तु हरस्व भवत्येव, क्लेशः नास्ति। अत्र प्रत्ययम् आदाय एकान्तवद् भावेन किं क्रियते? संपूर्णे काण्डे प्रातिपदिकत्वम् आदाय हरस्वं विधीयते, है? परञ्च काण्डे इत्यत्र प्रत्ययः स्त्री प्रत्यय चानुपसर्जनेन पठितम्, अनुपसर्जनं प्रधानम्। तत्र समासः भवति तत्र स्त्री प्रत्ययस्य अप्राधान्यं, समासस्य प्राधान्यम्। अन्यत्र स्थल हो गया, चलो अत्रैव। मैंने कुल मिलाकर के अत्र किं जातम्? काण्ड इत्यत्र द्रव्यत्वम् अस्ति स्वतंत्र रूपेण, परञ्च यदा गी इति क्रियते चेत् विभक्ति सत्यां, विभक्तौ सत्यां क्रियते गुणे एकादेशे कृते, तर्हि काण्डे इत्यत्र प्रातिपदिकत्वं यद् वर्तते तच्च प्रातिपदिकं सत्वप्रधानं नास्ति, सत्वप्रधानं कारकप्रधानम् अस्ति, अस्ति न वा? तर्हि तेन सूत्रेण तु तत्रैव हरस्वो भवति, यत्र अत्र तु सत्वप्रधानम् अस्ति एव नहि, तर्हि हरस्वस्य प्रवृत्तिरेव न। तर्हि कथं भवता उक्तं? प्रत्यान्त परिदासः न क्रियते चेत् हरस्व प्राप्तिः, अतएव यद्यपि इत्यादिना तत्पक्षम् उपस्थापयति शब्दरत्नकारः। यद्यपि प्रातिपदिक ग्रहणं
सत्व प्रधानम प्रातिपदिक ग्रहणार्थम वर्तते। ह्रस्वो नपुंसके प्रातिपदिकस्य तस्मिन् सूत्रे यत् प्रातिपदिक ग्रहणं वर्तते तत् प्रातिपदिक ग्रहणं केवलं सत्व प्रधान प्रातिपदिकस्य ग्रहणार्थम एव वर्तते, न तु सत्व प्रधान प्रातिपदिकस्य ग्रहणे। अवगतम? तर्हि अत्र सत्व प्रधान भूतत्वात्, सत्व अप्रधान हो गया ना, तस्मात् अत्र तेन सूत्रेण ह्रस्वस्य प्राप्तिरेव नास्ति। यदि प्राप्तिरेव नास्ति चेत् प्रत्यांत परिविदास्य का आवश्यकता? अवगतम? भवतु नाम तस्यापि निवारणं करिष्यामः। इदानीं तु ह्रस्वस्य प्राप्ति नास्ति। भवता उच्यते किं? सूत्पत्ति भविष्यति? तदपि न भविष्यति। तदपि न, कथं न भविष्यति भो? नहीं, कथं न भविष्यति? यत्र संख्या कर्मादीनाम् अन्वयः तत्रैव सुबुत्पत्तिः। सुबुत्पत्ति कुत्र भवति? यत्र संख्या कर्मादीनां विवक्षा भवति, एकत्वं, द्वित्वं, त्रित्वं इत्यादीनाम् अपेक्षा भवति, तत्रैव तु भवति न। अत्र तु संख्या कर्मादीनाम् अपेक्षा नास्ति। संख्या कर्मादि योगः एव नास्ति। सत्यम् इति अन्यः पक्षः। परञ्च यत्र संख्या कर्मादीनाम् अपेक्षा भवति तत्रैव सुत्पत्तिः। अतः संख्या कर्माद्योगाभावात् सुबुत्पत्तिरपि न। अवगतम्? अवगतम्? तर्हि अनेन किं कथितम्? अनेन किम् उक्तम्? यत्र संख्या कर्मादीनां विवक्षा न भवति तत्र औत्सर्गिकं तु सुबुत्पत्ति भवत्येव पदत्व साधनाय भवति न। भाई अव्यस्थले तु संख्या कर्मादीनां विवक्षा न भवति, परञ्च अपदं न प्रयुञ्जीत इति कृत्वा पदत्व सिद्धये तु औत्सर्गिकम् एकवचनं भवत्येव। तो कथं भवता उच्यते यत् संख्या कर्मादीनां विवक्षा नास्ति चेत् तर्हि सुत्पत्तिः न भविष्यति, औत्सर्गिकम् एकवचनं तु भविष्यत्येव। नहीं, तदपि न। तदपि कथं? गमकं विना अनुत्पत्तेः। एवं इच्छा न भवति यत्र कुत्रापि औत्सर्गिकम् एकवचनम् अस्तु। यत्र गमकं भवति तत्रैव भवति। अव्ययादाप्सुभः इति गमकम् अस्ति, तदेव अव्ययम् इत्यादि स्थले तत्र सुत्पत्तिः भवति। तो गमकं विना औत्सर्गिकम् अपि एकवचनं न भविष्यति। अतः सुत्पत्तेः कथा एव नास्ति। ह्रस्वस्य प्राप्ति रूप दोषा एव नास्ति। निद्रा अस्ति नास्ति, तदा सापि कदाचित् आगच्छति मध्ये। भवतः ये भी आवश्यक है, इदमपि आवश्यकम्। मध्ये मध्ये यदि एवं कदाचित् किं भवति, विधात्रा किमुक्तम्? विभूषणं मौन अपण्डितानाम्। अपण्डितानां कथं प्रतिष्ठा भवेत् इति धिया विचार्य विधात्रा किं कृतं? स्वायत्तम् एकान्तं विचिन्त्य किं कर्तव्यं मूर्खाणां कृते, तस्य प्रतिष्ठा कथं भवेत्? यतो हि सोऽपि जनः अस्ति, एतावता तस्य अप्रतिष्ठा समाजे न स्यात् इति सम्यक्तया एकान्ते विचार्य एकम् आभूषणं प्रदत्तं। किं? मौनम्। यत्र विदुषां समाजः तत्र मौनेन भाव्यम्। अन्यथा यदि उच्यते चेत् सर्वं गुह्यं प्रकाशेत्, एवं भवति न वा? एवमेव किं भवति, निद्रा तन्द्रादयः समाधौ भवति प्रमाणम्।
ध्यानेन सर्वं शृणोति इति ज्ञापनाय अपि निद्रा बोधयति नाहं निद्रायाम् अस्मि, ध्यानेन सर्वं शृणोमि। तर्हि अहम् एतदेव जानामि, नस्माकं कोऽपि छात्रः छात्रा वा निद्रायां वर्तते, अपि तु तन्द्रायाम् अपि न वर्तते, अपि तु ध्याने वर्तते इति कृत्वा, है ना, यतोहि सम्यक् अध्यापनं भवति चेत् तर्हि वरं, है ना, मध्ये मध्ये एवं भवति। अर्थात् शास्त्रचर्चां निरसं व्याकरणं भवति, परञ्च यदि बुद्धौ आगच्छति तर्हि महत् आनन्दस्य अनुभूतिः भवति। तत्र केनापि यदि उच्यते व्याकरणे निरसं व्याकरणमिति, नहि भो। यदि पदपदार्थस्य ज्ञानं भवति चेत् तर्हि अत्रापि आनन्दस्य आधिक्यं भवति। अवगतं? तर्हि तदुच्यते गमकं विना तदुत्पत्तेः, अर्थात् गमकं नास्ति एतावता सुबुत्पत्तेरपि प्रसंगः नास्ति। अतः प्रत्यांत परिदासस्य का आवश्यकता? अवगतम्? कथंचित् यदि एवं उच्येत, किं कथंचित् भवता किमुक्तम्? औत्सर्गिकम् एकवचनं स्यात्। यदि कथाचित् करिष्यामि सुबुत्पत्तेः, तर्हि सुपो धातु प्रातिपदिकस्य इति सूत्रेण तस्य लुक् भविष्यति। तर्हि उच्यते तदपि न, यतोहि सुपो धातु प्रातिपदिको इति सूत्रेण तु सुपो धातु इति लुगपि न, धातु साहचर्येण सुप तिंग तिंग इतर सुप, ध्यानं दातव्यं, सुप तिंग इतर समविव्याहृतस्यैव तेन लुग विधानात्, तेन अर्थात् ह्रस्वो नपुंसके प्रातिपदिकस्य इति सूत्रेण धात्ववयवस्य प्रातिपदिकस्य अवयवस्य लुक् भवति। कुत्र? सुप तिंग तदितर, तदितर नाम उभयो एकं, तत्र समविव्याहृतस्यैव लोपः। अत्र किम् उच्यते भवता? एकांत देशमादाय विभक्ति एकादेशम् एकादेश विधाय प्रत्यांतत्वमपि तत्र प्रातिपदिकत्वमपि सर्वम् एकीकृत्य क्रियते। अवगते? अवगतम्? अतएव तस्य प्रातिपदिकावयवत्वेन तस्य ग्रहणमेव न भविष्यति। अतः लुकप्रसंगोऽपि न इति आचार्य एवं च प्रत्यांत पर्युदासो न कर्तव्यः। अतः प्रत्यांत पर्युदासस्य आवश्यकता नास्ति इति सूत्रशेषे भाष्ये एतत् सर्वं ध्वनितम्, अर्थात न प्रत्यक्षतया उक्तम्, परञ्च तेन भाष्येन एतत् उपस्थापितं यत् प्रत्यांत पर्युदासं विना अपि कार्यं भविष्यति इति। परम् अच्छा, अन्यत् किं भवता उक्तं? क्वचेरन् इत्यादि स्थले किं भविष्यति? किमुक्तं? न लोप प्रसंगः। तो कहता है क्वचेरन् इत्यादौ अपि न नान्तस्य लोपः। क्वचेरन् इत्यादि स्थलेपि न लोप प्रातिपदिकस्य सूत्रेण न लोपस्य प्रसंगः नास्ति। कथं? तत्रापि नास्ति। इदानीं भवता किम् उच्यते? यदि प्रत्यांत ग्रहणं न क्रियते चेत् तर्हि पचेरन् इत्यत्र प्रत्ययस्य लुक्
एवं यः पूर्वम् अस्माभिः नियमः उपस्थापितः प्रत्यान्त परिदासेन प्रत्यान्त परिदासो तत्र न गृह्यते तर्हि तत्र प्रातिपदिकत्वं प्रातिपदिकस्य अन्तः कः नकारः तस्य लोपप्रसङ्गः अतएव प्रत्यान्त परिदासः कर्तव्यः इत्येव उच्यते भवता इदानीम् अहं कथयामि तत्रापि लोपो न भविष्यति न लोपः प्रातिपदिकान्तस्य इति सूत्रेण कथमिति चेत् तर्हि सूत्रमेव प्रमाणं तर्हि सूत्रमेव प्रमाणं किं नहीं सर्वस्मिन् किमुक्तं कुत्र कस्मिन् सूत्रे तर्हि तत्रापि उक्तम् तादृशं किमपि सूत्रं यत्र सर्वस्मिन् इत्यस्य उल्लेखः तत्रापि अस्ति अस्मिन् नचिकेयो अस्मात् तत्रापि तु अस्ति एव आदेशस्तु अस्ति हाँ नहीं अत्र मूले किं लिखितं मूले किं लिखितं सर्वस्मिन् इत्यादौ नकारोच्चारण सामर्थ्येन सर्वस्मिन् इत्यादौ नकारोच्चारण सामर्थ्येन न लोपः सत् प्रयोगस्तु तावत् प्रमाणत्वेन स्वीकर्तुं न शक्यते प्रमाणं किं सूत्रं भाष्यवचनं व्याख्यानं तस्मिन् इति वक्तव्यं तस्मिन् इत्यपि वक्तव्यं तस्मिन् इत्यत्र नकारस्य सूत्रे एव कृतमस्ति तर्हि एवं भूतं यत्र यत्र गसि यथा तेन उक्तं गसिगयोः इस्मिन् इति नकारोच्चारणं विधाय उक्तं तो यदि सर्वत्र भवता कथनं यद वर्तते यद प्रत्यान्त परिदासः न क्रियते चेत तर्हि नकार लोपः स्यात् तल्लोपोपि न भविष्यति नकारोच्चारण सामर्थ्यात् अतः पचेरन इत्यादि स्थलेपि न लोप प्रसंगः कांडे कुंडे इत्यादि स्थलेपि न हरस्व प्रसंगः तस्मात् प्रत्यान्त परिउदासस्य आवश्यकता नास्ति इति बोध्यम् अवगतम् इत्थम् हरिषि करोसि तत्र तु उक्तमेव न कार्यकाल पक्षमादाय हरिषु करोसि इत्यत्रैव प्रत्यान्तस्य कृतं तत्र सर्वमपि साधितं तत्र क्लेशः कः उपस्थापितः पचेरन नहीं तत्र पूर्व पक्षमादाय किं कृतं शुभोत्पत्ति तस्य लोपो सर्वं कृत्वा अन्ते किं कृतं सात्पदादयो इति सूत्रेण सत्व निषेधापत्तिः अतएव प्रत्यान्त ग्रहणं कर्तव्यं तदेव उक्तं न तदेव प्रश्नत्वेन इदानीं भवता उच्यते यत् पचेरन कांडे कुंडे इत्यादि स्थले प्रत्यान्त परिदासस्य आवश्यकता नास्ति चेत्
अस्तु नाम हरिषु करोसि इत्यादौ कथम, हाँ? हरिषु करोसि इत्यादौ पि यदा स्वादि कर्मादि विवक्षा नास्ति चेत, गमकम नास्ति चेत, तर्हि तस्य प्रसंग एव नास्ति। हाँ? प्राक्पदिकस्य प्रसंग एव नास्ति। एतावता सर्वत्र प्रत्यान्त परिदासं विनैव कार्यं सेत्स्यति इति कृत्वा प्रत्यान्त परिदासस्य यद्यपि खंडनं तु विहितं, परञ्च कथयति एतादृश क्लिष्ट कल्पनापेक्षया प्रत्यान्त परिदासः कर्तव्यः इति प्राचीनानां मतं। यद्यपि भाष्यकारे वचनेन भाष्यकार व्याख्यानेन इदं ध्वनितं भवति यत् प्रत्यान्त परिदासो नास्ति, अवगतम्, प्रत्यय परिदास एव कर्तव्यः इति इदानीं पक्षः समुपस्थापितः एतावत् पर्यन्तम्। अस्तु। हाँ हाँ, भवत्पक्षे अस्य चारितार्थ्यं केनापि प्रकारेण निरूपणं संभवं न, तत्र तस्य स्वांशे चारितार्थत्वं न भविष्यति। हाँ? तदा उक्तं न, वही स्वांशे चारितार्थं कथं भविष्यति, यदा भवता उच्यते यत् विशेषापेक्षम् एव इदं ज्ञापकं वर्तते, तर्हि विशेषापेक्षस्थले यत्र यत्र नहीं इति प्रश्न विशेषापेक्ष, अतएव सामान्यापेक्षिकं ज्ञापकम् अस्तु, अतएव सामान्यापेक्षिकं ज्ञापकम् अस्तु। विशेषापेक्षक ज्ञापने भवतां कथने अस्य स्वांशे चारितार्थ्यं दुर्निरूपं स्यात्, अतएव यदि सामान्यापेक्षं स्वीक्रियते चेत् तर्हि तत्र क्षतिः नास्ति, अतएव दुरूपणीयं पूर्वस्मिन् पक्षे वक्तव्यम्। अवगतम्? आगे बढ़े। हाँ, कुत्र? हाँ, सुपोधातु इति लुगपि न, सुपोधातु इति लुगपि न भविष्यति। कथं? प्रातिपदिकस्य अवयवस्य यत्र लुप भवति तत्रे भवति सामान्य अर्थः, एवं च धात्ववयवः तत्रे भवति। अवगतम्? तर्हि काण्ड इति केवलं यदा स्यात् तदा प्रातिपदिकस्य काण्ड इत्यस्य इत्यस्मात् यदा सु स्यात् तदा एव तस्य लोपः, यतोहि प्रातिपदिकावयवः सु भविष्यति। अत्र सु इत्यत्र एकान्ते देशे विभक्ते देशो नान्तवद् विक्रियते चेत् तत् सु इत्यस्य प्रत्ययत्वात्, सु इत्यस्य प्रत्ययत्वात् स प्रातिपदिकावयवोऽपि नास्ति, धात्वावयवोऽपि नास्ति। एतावता सुपतिङन्तर, सुपतिङ् इत्येतर भिन्नस्य प्राप्तिरेव नास्ति, एतावता अत्र लुगापत्तिरपि न भविष्यति इति तात्पर्यम्। न कथम् एवम्? अवगतम्? अतएव उच्यते किं? पचेरन् सर्वस्मिन् इत्यादौ नकारोच्चारण सामर्थ्येन न लोपः, तथापि एतावत् उच्यताम् शब्दरत्ने, तथापि एतावत् क्लिष्टकल्पनापेक्षया लाघवात् पर्युदान्त परिदास एव उचित इति भावः। कस्मिन् पक्षे? मूलकार पक्षे। मूलकार पक्षे एतावता यद्यपि एवं रीत्या पृथक पृथक कल्पनया
पृथक पृथक नियम साधनेन यद्यपि प्रत्यांत परिदासं विनापि कार्यं स्यान्नाम परञ्च अयि भोः यथा साक्षात् प्रत्यांत परिदासं कृत्वा यदि सरलया रीत्या एव सर्वत्र कार्य सिद्धि भवति कथं छात्राणां बुद्धो एवं क्लिष्टकल्पना आरोपणीया इति उद्देश्य उच्यते तथापि तद् भावः इति तात्पर्यम् अवगतम् अन्यत्र इति शब्दरत्नं जातम् हाँ अग्रे किमस्ति उक्तार्थे साम्नं शब्दरत्नं अथात्वादिति कस्य तत्र कुत्र लिखितं मूले यत् इति पृथक् एकः अन्यः पक्षः अत्र केचन जनाः कथयन्ति अयि भोः प्रत्यय परिदासस्य आवश्यकता नास्ति प्रत्यय परिदासः न कर्तव्यः कथं प्रत्यांत परिदासेनैव गतार्थत्वात् प्रत्यांत परिदासः अस्त्येव तेनैव तस्य गतार्थता तेनैव कथं गतार्थता व्यपदेशिवद्भावे कथं गतार्थता व्यपदेशिवद्भावो नाम अरे सामान्येन वक्तव्य आमुख्य मुख्यवद् व्यवहारः व्यपदेशः आमुख्य मुखवद् व्यवहारः व्यपदेशः मुख्यं नास्ति तथापि मुख्य व्यवहारः यत्र भवति तत्र व्यपदेशवद् अर्थात एकस्मिन् आरोपः अन्यत्र अन्यस्य आरोपः एव व्यपदेशः तदेव भवति न देवदत्तस्य एकैव पुत्रः वर्तते तस्मिन् पुत्रे यदि कश्चन जनः कश्चन तं पृच्छति पितरं प्रति अयि वो भवतां ज्येष्ठस्य पुत्रस्य किं नाम देवदत्तः कनिष्ठस्य किं नाम देवदत्तः मध्यस्य किं नाम देवदत्तः शास्त्रे अस्यापत्यम् अकारस्य अपत्यार्थे यदा प्रत्ययः क्रियते तदा ई भवति तत्र केवलं प्रत्ययमात्रम् अवशिष्टम् अस्ति तत्र प्रत्यांतस्य प्रातिपदिकसंज्ञा क्रियते न प्रातिपदिकात् तदितान्तत्वात् प्रातिपदिकसंज्ञा न भविष्यति तदितान्तस्य प्रातिपदिकसंज्ञा न भवति इत्यत्र सु न भवति न तर्हि कृदन्तत्वं तदितान्तत्वात् तदितान्तत्वं कुत्र भवति यत्र अन्ते तद्धित् प्रत्ययः अत्र अन्त कस्य अन्ते वर्तते अकारस्तु अस्त्येव नहीं तर्हि अन्तत्वं कथम् अन्तत्वं नास्ति तर्हि तद्धितान्तत्वं कथम् भवतु न अरे तत्रैव व्यवहारः तत्रैव मुख्य व्यवहारः तत्रैव प्रत्यांतत्वम् आगच्छति अरे वा अवगतं न वा एकः पक्षः प्रसंगः समाप्तः अन्यः पक्षः तो ये अवगतम मैं बहुत आनंद आया आप लोगों के साथ और जब कभी समय मिलेगा हालांकि मैं सोच तो रहा था कि अर्थवत धातु और प्रत्यय प्रातिपदिकम को